भगवान् शम्भु। मङ्गलं वृषभध्वजः मङ्गलं पार्वतीनाथ मङ्गलाय तनोहरः। ॐ शुक्लां ब्रह्मविचारसार परमा मात्यां जगद्व्यापिनीं वीणां पुस्तकधारिणीं अभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां बुद्धिप्रदां शारदां। खर्वं स्थूलतनुं गजेन्द्रवदनं लम्बोदरं सुन्दरं प्रस्यन्दन्मदगन्धलुब्धमधुप व्यालोलगण्डस्थलं दन्ताघातविदारितारिरुधिरै सिन्दूरशोभाकरं वन्दे शैलसुतासुतं गणपतिं सिद्धिप्रदं कामुदं सिद्धिप्रदं कामुदं सिद्धिप्रदं कामुदं। वागरथाविव सम्पृक्तौ वागरथप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ पार्वती परमेश्वरौ। ॐ श्री नमः गणाधिपतये नमः भगवती शाम्ब सदाशिवाय नमः। हरिः ओम्। अपवित्रः पवित्रो वा सर्वावस्थां गतोऽपि वा यः स्मरेत् पुण्डरीकाक्षं स बाह्याभ्यन्तरः शुचे। पुण्डरीकाक्ष पुनातु पुण्डरीकाक्ष पुनातु पुनातु मां पुण्डरीकाक्षः। तिराचमनम्। ॐ केशवाय नमः। केशव पुनः नारायण नारायण नारायणाय नमः। नारायण पुनातु। ॐ माधवाय नमः। माधव पुनातु। हस्तो प्रक्षाल्य ऋषिकेशाय नमः। आसनशुद्धे। ॐ पृथिवी त्वया धृता लोका देवी त्वं विष्णुना धृता त्वं च धारय मां देवी पवित्रं कुरु च आसनं पवित्रे धारणम्। ॐ पावितरेस्तो वैष्णव्योषाविदुर्वाः प्रशव उदपुना मच्छधरेण पावितरेण सूर्यस्य रश्मिभिः तस्य ते पावितरापदे पावितरापूतस्य यत्कामः पुनीतक्षकेयं। अथ शिखाबन्धनमुं मानस्तु केतनयेमान आयुखिमानो गोखुमानो असवेखुरेरिखः मानो वीरानुद्रभामिनो वधीरिह विग्मान्तः सदमित्वा हवामहे स्वस्ति तिलकधारणं भस्मधारणम्। ॐ सुचक्षा अहमक्षीभ्यां भूयासिगुं सुवर्चामुखेन सुसत्कर्णाभ्यां भूयाशम्। अथ प्राणायाम्यः। ओंकारस्य ब्रह्मार्थिर्दैवी गायत्री छन्दः अग्निपरमात्मा देवता शुक्लवर्ण सर्वकर्मारंभे विनियोगः। ॐ भुः ॐ भुवः ॐ स्वः ॐ महा ॐ जनः ॐ तपः ॐ आपुज्योतिरसमृतं ब्रह्मभूर्भुवस्वरों ब्रह्मभूर्। हस्तो प्रक्षाल्य ॐ आपुज्योतिरसोऽमृतं ब्रह्मभूर्भुवस्वरों। हस्ते यच्छतपुष्पाणि मादाय मङ्गलमन्त्राणि पठेयुः। हरिः ओम्। ॐ स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहदसवामरुतः वृष्णिमातरः सुभञ्जावानो विदधे कोजगमयः अग्निर्जिह्वामनवः सूरजक्षसो विश्वेनो देवा अवशागमन्निहा भदरं कर्णेभिः शृणुयाम देव भदरं पश्चेमाशव्रजतराः स्थिरैरङ्गै तुष्टुवाग्गुंसस्तानो भर्वसे महि देवहितं जदायुः शतमिन्नु शरदो अन्ति देवा जतरानश्चकराज्जरशान्तनूनां उदरासो जतरा पितरो भवन्ति मानो मदयारीरिखत युर्गन्त्योः आदितिर्द्यौरादितिरन्तरिक्षमादितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जानितवमाद्यौहौ शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोखदयः शान्तिः वानस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरिधिं शान्तिर्शान्तिर्सुशान्तिर् सर्वारिष्ट शान्तिर्भवतु। स्वस्ति श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणी हिरण्यगर्भाभ्यां नमः। सचीपुरन्दराभ्यां नमः। मातृपितृचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। वास्तुदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः इति नमस्कृत्य। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरस्य विकटो विघ्ननाशो विनायक धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननां द्वादशैतानि नामानि यः पठेच्छृणुयादपि पूजारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सङ्कटिश्चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधनं देवं सजवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तयेत्। अभिप्सिद्ध्यार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरत्तस्मै गणाधिपतये नमः। सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम् येषां हृदयस्थो भगवान् मङ्गलाय तनोहरि। तदैव लगनं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्घ्रियुगं लाभस्तेषां जयस्तेषां कुतस्तेषां पराजय येषामिन्दे परश्यामो हृदयस्थो जनार्दन। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरा तत्र श्रीविजयो भूतिर्ध्रुवानीतिर्मतिर्मम। अनन्याश्चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। स्मृते सकलकल्याणं भाजनं यत्र जायते पुरुषं तमुदं नित्यं वदरामि शरणं हरिं। सर्वेष्वारम्भकारेषु त्रिभुवनेश्वरः देवादिशन्तु नः सिद्धिं ब्रह्मेशान जनार्दनं। विश्वेशं माधवं दुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गा भवानीमर्कर्णिकां वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा। निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं गुरुं भानुं ब्रह्मा विष्णुमहेश्वर सरस्वती प्रणं जादौ सर्वकार्यार्थसिद्धये। त्रिवेणीं माधवं सोमं भरद्वाजं च वासुकिं वन्दे अक्षयवटं शेषं प्रयागं तीर्थनायकं। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुरु साक्षात् परब्रह्मा तस्मै श्री गुरवे नमः। देवी सुरेश्वरी भगवती गंगे त्रिभुवन तारण तरल तरंगे शंकर मोले विहारिणे विमले। मम मतिरास्तांस्तव पदकमले श्रीगङ्गादिव्यै नमः, यमुनादिव्यै नमः, सरस्वतीदिव्यै नमः, श्रीमन्महागणाधिपतये नमः। अधस्ते गन्धाक्षतपुष्पाणि द्रव्यं च मादाय सङ्कल्पं वाक्यानि स्मरेयुः। अथ सङ्कल्पः। ॐ श्री विष्णवे नमः। ॐ श्री विष्णवे नमः। ॐ श्री विष्णवे नमः। विष्णुर्विष्णुर्विष्णुः स्वस्तिस्त्री समस्तजगदुत्पत्तिस्थितिलयकारणस्य रक्षा शिक्षा विचक्षणस्य प्रणतपारिजातस्य अशेषपराक्रमस्य श्रीमदनन्तवीर्यस्यादिनारायणस्य अचिन्त्यापरमितिशक्त्या ध्रियमाणानां महाजलौघमध्ये परिभ्रमतामनेककोटिब्रह्माण्डानामेकतमे अव्यक्तमहङ्कारपृथिव्यप्तेजो वायवाकाशाद्यावरणैरावृते अस्मिन् महति ब्रह्माण्ड आधारशक्तिस्त्रिदाराहतरोष्ट्राङ्ग्रविराजिते कूर्मा नन्त वासुकी तक्षक कुलिक कोटक पद्म महापद्म शङ्खाद्यष्ट महानागैध्रियमाणे ऐरावत पुण्डरीक वामन कुमुदाञ्जन पुष्पदन्त सार्वभौम सुप्रतीकाष्टदिग्गजो परिप्रतिष्ठितानाम् अतल वितल सुतल तलातल रसातल महातल पाताल्लोकानामुपरि भागे पुण्यकृन्निवासभूतभुर्लोक भुवर्लोक स्वर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य सप्तलोकानामधो भागे चक्रवालशैलमहावलयमागमध्यवर्तिनो महाकाल महाफणिराजशेषस्य सहस्रफणामणिमण्डलमण्डिते दिग्दन्ति शुण्डाद्दण्डोद्दण्डिते अमरावती शोकवती भोगवती सिद्धवती गान्धर्ववती काशी काञ्ची अवन्त्यलकावती यशोवतीति पुण्यपुरिप्रतिष्ठिते लोका लोकाचलवलयिते लवणक्षसुरासर्पिद्धति क्षीरोदकारणवपरिभृते जम्बूप्लक्षकुशक्रौञ्च शाकसाल्मलिपुष्कराक्ष सप्तदीपयुते गंगा भागीरथी गोदावरी क्षिप्रा यमुना सरस्वती नर्मदा त्राप्ति चंद्रभागा कावेरी पयुष्णी कृष्णा विडिया भीमरथी तुंगभद्रा ताम्रपर्णी विशालाक्षी चरणवती वित्रवती कौशिकी गंडकी विश्वामित्री सरयू कर्तूया ब्रह्मानंदा महित्यनेक पुण्यनदी विराजिते दंडक विंध्यक चंपक बदरिक महिलांगुहेच्छुकनयमिक्कदलिक देवदारपाख्यतसारण्ये युते भारतवर्षे भरतखंडे जम्बूद्वीपे आर्यावर्तैकदेशान्तर्गते अद्यस्थाने शुभशोभेन मुहूर्ते प्रभाति षष्टि संवत्सराणां मध्ये पिङ्गलनामधेय संवत्सरे उत्तरायणे रवौ वसन्तऋतौ मासानां मासोत्तमे मासे चैत्रमासे शुक्लपक्षे अद्य चतुर्थीयां तदुपरान्ते पञ्चम्यां महासुपुण्यतिथौ भौमवासरान्वितायां शुभनक्षत्रे शुभयोगे शुभकरणे शुभराशे स्त्रीचन्द्रे शुभराशे स्त्री सूर्ये शुभराशे स्त्री भगवद्देवगुरौ श्री श्री शुक्रहेषु यथा यथा राशे स्थाने स्थितेषु सत्सु एवं ग्रहगुणगण विशेषण विशिष्टायां लीलायां महासुपुण्यतिथौ घृतकौशिकगोत्रोदपन्नोऽहं अजयकुमार शर्माहं श्रुतिपुराणोक्तफलप्राप्त्यर्थं शर्मणो अभिलषितकामना षण्सिद्ध्यर्थं प्राप्तिलक्ष्मी प्राप्तिलक्ष्म्याः चिरकालसंरक्षणार्थं सर्वविधिकल्याणहेत्यर्थम् आयु आरोग्य वृद्ध्यर्थं तथा च धनधान्यादिप्राप्त्यर्थं तथा च सर्वप्रकारेण कल्याणहेत्यर्थं मनो अभिलषितकामना षण्सिद्ध्यर्थं श्री भगवते साम्ब सदाशिव चरणारविन्द कृपा प्राप्तिहेतुकामनायाः श्री हनुमद्देवताः चरणारविन्द प्रसन्नार्थं भौमवासरव्रत समये अद्य दिवसे भगवते साम्ब सदाशिव चरणारविन्द सन्निकटौ त्रिवेणी संगम सन्निकटौ प्रकोष्ठादन्तर्गतेन यथालब्धोपचारैः परमितमादिसाज्ञानुसारेण पूजनं तदुपरान्ते यथालब्धोपचारैः सामग्री अनुसारेण पातालजलमिश्रित दुग्धजलमिश्रित श्री भगवते साम्ब सदाशिव चरणारविन्द षडङ्गरुद्राभिषेक सङ्कल्पमहं करिष्यामि वयं करिष्यामहे। ॐ जाग्रतो दूरमुदै दैवन्तदु सुप्तस्य तथैवैति दूरङ्गमञ्ज्योतिखाञ्ज्योतिरेकं तन्मे मनहं शिवसङ्कल्पमस्तु सङ्कल्पसिद्धिरस्तु शुभं भवति शुभानि सम्भवन्तु सत्याः सन्तु यजमानस्य कामः सत्याः सन्तु मम कामः। ॐ श्री भगवते साम्ब सदाशिवार्पणमस्तु। अथ ॐ श्योना पृथिवीनो भवानिक्षरा निवेशनी जच्छानः सर्वसप्रथाः पृथिव्यै नमः आधारशक्ते नमः भूम्यै नमः। ध्यानं समर्पयामि ध्यानार्थे अक्षतपुष्पाणि समर्पयामि। श्री पृथिव्यै नमः आधारशक्ते नमः गन्धाक्षतपुष्पाणि समर्पयामि। आधारभूता जगतस्तुमेका महिस्वरूपेण यतस्थितांसि अपां स्वरूपस्थितया तु एतद्दाप्यायते कृष्णमलङ्गवीर्ये। आधारशक्ते नमः भूम्यै नमः ध्यानं समर्पयामि। पुनः अक्षतपुष्पाणि मादाय दीपदेवता ध्यानमों हरिः ओं मा चन्द्रमा मनसोज्जात् चक्षुः सूर्जौ अजायत श्रोत्राद्वायुष प्राणस्य मुखात् निगरजायत। दीपस्थदेवताभ्यो नमः। धर्मराजाय नमः। ध्यानं समर्पयामि। ध्यानार्थे अक्षतपुष्पाणि समर्पयामि। गन्धाक्षतपुष्पाणि समर्पयामि। दीप भो शुभं करोतु कल्याणम् आरोग्यं सुखसम्पदा मम बुद्धि प्रकाशाय पूजा दीप नमोस्तुते। कर्मसाक्षिणे नमः। धर्मराजाय नमः। तदुपरान्ते हनुमद्देवताः चरणारविन्द ध्यानं प्रार्थनां मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। अतुलितबलधामं हेमशैलावदेहं धनुजवनकृशानं ज्ञानिनामाग्रगरुडं सकलगुणनिधानं वानराणामुधीशं रघुपति प्रियभक्तं वादजातुं नमामि। रघुपतिप्रियभक्तं वादजातुं नमामि। श्री गुरुचरण सरोज रज निज मन मुकुर सुधार बरनौ रघुबर विमल जस जोधायक फलचार बुद्धिहीन तनु जानिके सुमिरो पवन कुमार बल बुद्ध विद्या देहु मही हरहु कलेश विकार। जय हनुमान ज्ञान गुण सागर जय कपीस तिहु लोक उजागर। रामदूत अतुलित बल धामा अंजनी पुत्र पवन सुत नामा महावीर विक्रम बजरंगी कुमति निवार सुमति के संगी कंचन वरन विराज सुबेशा कानन कुंडल कुंचित केशा हाथ वज्र ध्वजा विराजे कांधे मूज जनेऊ साजे। शंकर सुमन केसरी नंदन तेज प्रताप महाजगवंदन विद्यावान गुणीयत चातुर राम काज करिबे को आतुर। प्रभु चरित्र सुनबे को रसिया राम लखन सीता वन बसिया। सूक्ष्म रूप धरि सियहि दिखावा विकट रूप धरि लंक जरावा। भीम रूप धरि असुर संहारे रामचंद्र के काज सवारे। लाय सजीवन लखन जियाए श्री रघुबीर हरषि उर लाए। रघुपति कीन्ही बहुत बड़ाई तुम मम प्रिय भरत ही सम भाई। सहस बदन तुम रोजस गावे अस कहि श्रीपति कंठ लगावे। सनकादिक ब्रह्मादि मुनीसा नारद सारद सहित हिंसा। जम कुबेर दिगपाल जहाँ ते कवि कोविद कहि सके कहाँ ते। तुम उपकार सुग्रीव कीन्हा राम मिलाए राजपद दीना। तुमरो मंत्र विभीषण माना लंकेश्वर भय सब जग जाना। जुग सहस्त्र जोजन पर भानु लील्योता हि मधुर फल जानु। ब्रह्मुद्रिका मेल मुख माही जलधि लागी गए अचरज नाहि। दुर्गम काज जगत के जेते सुगम अनुग्रह तुमरे तेते। राम दुलारे तुम रखवारे होत न आज्ञा विद पैसारे। सब सुकल हैं तुम्हारी सरना तुम रक्षक काहू को डरना। आपन तेज समारो आपय तीनों लोक हाकते कापय। भूत पिशाच निकट नहीं आवे महावीर जब नाम सुनावे। नाशे रोग हरय सब पीरा जपत निरंतर हनुमत बीरा। संकट ते हनुमान छुड़ावे मन क्रम वचन ध्यान जो लावे। सब पर राम तपस्वी राजा तिनके काज सकल तुम साजा। और मनोरथ जो कोई लावे सोई अमित जीवन फल पावे। चारों जुग प्रताप तुम्हारा है प्रसिद्ध जगत जियारा। साध संत के तुम रखबारे असुर निकंदन राम दुलारे। अष्ट सिद्धि नवनिधि के दाता असबर दीन जानकी माता। राम रसायन तुमरे पासा सदा रहो रघुपति के दासा। तुमरे भजन राम को पावे जन्म जन्म के दुख बिसरावे। अंत काल रघुवरपुर जाई जहाँ जन्म हरि भक्त कहाई। और देवता चित्त न धरहि हनुमत से सर्व सुख करहि। संकट कटै मिटै सब पीरा जो सुमिरै हनुमत बल बीरा। जय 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 हनुमान गोसाई कृपा करहु गुरुदेव की नाहि। जो सदवार पाठ कर कोई छूटै बंध महासुख होई। जो या पढ़े हनुमान चालीसा होई सिद्ध साखी गौरीशा। तुलसीदास सदा हर चेरा की जय नाथ हृदय महडेरा। पवन तनय संकट हरण मंगल मूरति रूप राम लखन सीता सहित हृदय वसौ सुरभूप। लाल देह लालिल सय अरुधर लाल दुर्वज्र देह दानव दलन। जय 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 कपिशूर पवन सुत हनुमान की जय। बोलो भाई सब संतन की जय। बोलो भाई सब विप्रो की जय। ओम दुर्गा दिव्यै नमः। विद्युद्धाम समप्रभां रघुपतिस्कन्धस्थितां भीषणां कन्याभीकरबालखेटविलसधस्ताभिरासेवितां हस्तैः चक्रगदास्खेटविस्कांश्चापं गुणं तरजनीं बिभ्राणामल्लात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। श्रीमहाकाली महालक्ष्मी महासरस्वती दिव्यै नमः। चरणारविन्द ध्यानं समर्पयामि। पुनः लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये। श्रीरामचन्द्रं शरणं प्रपद्ये। श्री सत्यनारायण देवताः श्रीरामचन्द्र विष्णु देवताः चरणारविन्द प्रणमामि नमामि मुहुर्मुहुर्। पुनः मादाय वंशी विभूषितकरान्नवनीरदाभात् पीताम्बरादरुणबिम्बफलाधरोष्टात् पूर्णेन्दुसुन्दरमुखादरविन्दुनेत्रात् कृष्णात् परं किमपि तत्त्वमहं न जाने। श्रीकृष्णचरणारविन्द प्रार्थनां ध्यानं समर्पयामि। पुनः मादाय प्रकोष्ठादन्तर्गतेन सर्वे देवी देवताः चरणारविन्द ध्यानं हरिः ओं। गणानान्त्वा गणपतिगुं हवामहे प्रियाणान्त्वा प्रियपतिगुं हवामहे। निधीनां त्वा निधिपतिगुं हवामहे वशो मम आहमजानि गर्भदमा त्वमजासि गर्भदं मां नमो गणेभ्यो गणपतिभिश्च वो नमो नमो भ्रातृभ्यो भ्रातपतिभिश्च वो नमो नमो ग्रसभ्यो ग्रसपतिभिश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः। गणेशाय नमः। ध्याय ध्यानं समर्पयामि। पुनक्षतपुष्पाणि ओमरुडकमलसंस्था तद्रजः पुञ्जबरडाकरकमलधृतेष्टाभीतियुग्माम्बुजा च मणिमुकुटविचित्रालङ्किता कलभजालय सकलभुवनमाता सन्ततं श्री श्री नमः लक्ष्मी नमः। ॐ अम्बे अम्बिके अम्बालिके नमानयति कश्चन सतत्वकः सुभद्रिकां काम्पीलवासिनीं। ॐ गौर्यै नमः। ध्याय ध्यानं समर्पयामि। ध्यानार्थे आवाहनार्थे अक्षतपुष्पाणि समर्पयामि। पुनक्षतपुष्पाणि नन्दीश्वरदेवता ध्यानं हरिः ॐ मा आशुः शशानभृखभो न भीमो घनाघनः शोभणश्च रिखडीनां मा शङ्क्रन्दनो निमिख एकवीरः शतपुंसेना अजयसाकमिन्द्रः। नन्दीश्वराय नमः। ध्याय ध्यानं समर्पयामि। ध्यानार्थे अक्षतपुष्पाणि समर्पयामि। पुनः अक्षतपुष्पाणि मादाय मम स्कन्ददेवता ध्यानं हरिः ॐ मा जतक्रन्दः प्रथमं जायमान उदयन् समुद्रादुदवा पुरीखात शेनस्य पक्षा हिरण्यस्य बाहु उपतस्तुं महिजातन्ते अर्भन्न। ॐ स्कन्दाय नमः। ध्याय ध्यानं समर्पयामि। ध्यानार्थे अक्षतपुष्पाणि समर्पयामि। पुनः अक्षतपुष्पाणि मादाय सर्वदेवता ध्यानं हरिः ॐ मा नमोऽस्तु सर्वेभ्यो जय गे च पृथिवी मनोजन्तरिक्षे जय देवतेभ्यः सर्पेभ्यो नमः। नागाय नमः। नागराजाय नमः। ध्यानं समर्पयामि। ध्यानार्थे अक्षतपुष्पाणि समर्पयामि। पुनः अक्षतपुष्पाणि मादाय असंख्यातपितृमण्डल देवता ध्यानं हरिः ॐ मा असंख्याता सहस्राणि जय रुद्र अधिभूम्यां मा तीखा गुंसा त्रयोजनीव धनवानि तन्वसि। असंख्यातपितृमण्डल देवताभ्यो नमः। ध्यानं समर्पयामि। पुनः अक्षतपुष्पाणि मादाय वीरभद्रदेवता ध्यानं हरि ओं ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाशव्रजजत्राः स्थिरैरङ्गैस्तुष्टुवाग्ं सत्तनोभिर्वशेमहि देवहितं जदायुः। नमस्कन्दा ॐ वीरभद्राय नमः। ध्यानं समर्पयामि। पुनः अक्षतपुष्पाणि मादाय कुबेरदेवता ध्यानं हरिः ॐ मा कुविदङ्ग यवमन्तं यवं च यथाद्यातु न पूर्वं वियूय ये भोजनानि न ये वरिको नम उक्तिं जजन्ति। कुबेराय नमः। ध्यानं समर्पयामि। ध्यानार्थे आवाहनार्थे अक्षतपुष्पाणि समर्पयामि। कीर्तिमुखाय नमः। ध्याय ध्यानम् अक्षतपुष्पाणि समर्पयामि। कीर्तिमुखाय नमः। ध्याय ध्यानं समर्पयामि। ध्यानार्थे अक्षतपुष्पाणि समर्पयामि। तदुपरान्ते श्रीगौर्यै देव्यै नमः। ध्याय ध्यानं समर्पयामि। ध्यानार्थे अक्षतपुष्पाणि समर्पयामि। पुनः अक्षतपुष्पाणि मादाय बिल्वपत्रं सहितं श्रीभगवते शाम्ब सदाशिवचरणारविन्द ध्यानं हरिः ओम्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रतनाकलपोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तप्रसन्नं पदमासीनं समन्तात् स्तुति मम गणैर्व्याघकृत्यं वशानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं भगवते शाम्ब सदाशिवाय नमः। कालहर कष्टहर दुःखहर दारिद्र्यहर सर्वपापहर हर हर महादेव भगवते शाम्ब सदाशिवाय नमः। ॐ आगमार्थं तु देवानां गमनार्थं तु रक्षसां घण्टानादं प्रकुर्वेत तस्मात् घण्टां प्रपूज्यते घण्टस्य देवताभ्यो नमः। ध्यानं समर्पयामि। पाञ्चजन्याय विद्महे पावमानाय धीमहि तन्नो शङ्खः प्रचोदयात्। शङ्खस्य देवताभ्यो नमः। ध्यानं समर्पयामि। प्रतिष्ठापनम् ॐ मा मनोजूदुर्जगतां माजस्य बृहस्पतिर्जिज्ञं मन्तनोत्परिष्टं द्विजनपुंसमिमन्दधातो विश्वे देवाशैः मादयन्तामो प्रतिष्ठास्यै प्राणः प्रतिष्ठन्तु अस्यै प्राणः शरन्तु च अस्यै देवर्तमार्चाय मामहेति च कश्चन ध्यानं समर्पयामि। प्रतिष्ठापनं समर्पयामि। तदुपरान्ते पाद्योः पाद्यं समर्पयामि। हस्त्योर्घं समर्पयामि। मुखे आचमनीयं समर्पयामि। सर्वाङ्गे स्नानीयं जलं समर्पयामि। देवशतवासवितुः प्रसवेष्मिनो बाहुभ्यां पूषणो हस्ताभ्यां मा पाद्यर्घाचमनीयं जलं समर्पयामि। तदुपरान्ते शुद्धोदकिलस्नानं समर्पयामि। ॐ शुद्धबालः सर्वशुद्धबालो मणिबालस्यास्तविनः सेतः सेताक्षोरुडस्ते रुद्राय पशुपतये कर्णाजामा अवलिप्ता रौद्रानभूरूपाः पारजन्याः शुद्धोदकिलस्नानं समर्पयामि। भगवते शाम्ब सदाशिवाय नमः। गणेशाम्बिकाभ्यां नमः। महालक्ष्मी नमः। श्री दुर्गादेव्यै नमः। सर्वे आवाहित प्रतिष्ठित पूजित देवी देवताभ्यो नमः। प्रकोष्ठादन्तर्गतेन सर्वे प्रतिष्ठित पूजित देवी देवताभ्यो नमः। शुद्धोदकजलस्नानं समर्पयामि। शुद्धोदकजलस्नानान्ते शुद्धोदकजलस्नानं समर्पयामि। शुद्धोदकजलस्नानान्ते वयः स्नानं। जय शम्भुनाथ दिगम्बरम् करुणाकरं जगदीश्वरं जय शम्भुनाथ दिगम्बरम् करुणाकरं जगदीश्वरं अभयहारणं भवतारणं करुणाकरं जगदीश्वरं। पयः पृथिव्यां पय ओषधीकुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यं। सर्वे आवाहित प्रतिष्ठित पूजित देवी देवताभ्यो नमः। पयस्नानं समर्पयामि भगवती शाम्ब सदा शिवाय नमः। कामधेनुसमद्भूतं सर्वेषां जीवनं परं पावनं यज्ञहेतुश्च पयस्नानार्थं प्रतिगृह्यतां। पयस्नानं समर्पयामि भगवती शाम्ब सदा शिवाय नमः। पयस्नानान्ते एकाचमनीयं शुद्धोदकजलस्नानं समर्पयामि। ॐ आपो हिष्टामयो भुवस्तान ऊर्जे ददातना महे अणाय चक्षसे यो वः शिवतमो रसतस्य भाजयति हनः उसतीरिव मातरः तस्मा अरङ्गवामभो यशिक्षयाय जिन्वत आपूजन यथा च नः। पयस्नानं समर्पयामि। पयस्नानान्ते एकाचमनीयं जलं समर्पयामि। तदुपरान्ते दधिस्नानम्। ॐ दधिक्रावणो अकारिखं जिष्णोर्शिशवाजिनः सुरभिनो मुखाकरत्प्रण आयुगुंखितारिखत। पयस्नानं समर्पयामि। पयस्नानान्ते शुद्धोदकजलस्नानं शुद्धोदकजलस्नानान्ते दधिस्नानं समर्पयामि। ॐ गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेस्मिन् सन्निधिं कुरु। पयस्नानं समर्पयामि। पयस्नानान्ते शुद्धोदकजलस्नानं समर्पयामि। शुद्धोदकजलस्नानान्ते घृतस्नानम्। ॐ घृतं मिमिक्षे घृतमस्य योनिसृते घृतो घृतमोष्यधाम अनुपदम वहमादयस्वः स्वाहा स्वधा घृतं वृषभवक्षि हव्यं। घृतस्नानं समर्पयामि भगवते श्रीशाम्ब सदा शिवाय नमः। घृतस्नानं समर्पयामि। घृतस्नानान्ते शुद्धोदकजलस्नानं समर्पयामि। घृतस्नानं समर्पयामि। घृतस्नानान्ते पुनः शुद्धोदकजलस्नानं समर्पयामि। एकाचमनीयं जलं समर्पयामि। ॐ तश्चनसि भूतेषु गुहायां विश्वतो मुखो त्वं व्यज्ञस्त्वं वषट्कार आपुज्योतिरसोऽमृतं। घृतस्नानं समर्पयामि। घृतस्नानान्ते पुनः शुद्धोदकजलस्नानं समर्पयामि। ॐ त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्ध्याय दिगम्बराय तस्मै नकाराय नमः शिवाय। तस्मै नकाराय नमः शिवाय। घृतस्नानं समर्पयामि। घृतस्नानान्ते एकाचमनीयं जलं समर्पयामि। तदुपरान्ते मधुस्नानम्। मधुपादारिताय ते मधुचरन्ति सिन्धवः मार्धभिर्नः सनतवोखधीः मधुनक्तमुतोखसो मधुमत्पार्थिवगुंरजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमा अस्तु सूर्यः माधुर्गावो भवन्तु नः। मधुस्नानं समर्पयामि। मधुस्नानान्ते शुद्धोदकजलस्नानं समर्पयामि। ॐ मन्दाकिनी सलिलचन्दनचर्चिताय नन्देश्वर प्रमथनाथ महेश्वराय मन्दार पुष्प बहुपुष्पसुपूजिताय तस्मै नकाराय नमः शिवाय। शरक्रास्नानम्। ॐ अगुंसुनादे अगुंसुः पृच्छतां परुखा परुः गन्धस्ते सोममदतु मदाय रसु अच्युतः। शर्करास्नानं समर्पयामि। शर्करास्नानान्ते पुनः शुद्धोदकजलस्नानं समर्पयामि। पञ्चामृतस्नानम्। शिवाय गौरीवदनाप्रविन्द सूर्याय दक्षाध्वरनाशकाय श्रीनीलकण्ठाय वृषध्वजाय तस्मै शिकाराय नमः शिवाय। ॐ पञ्चनद्यः सरस्वतीमपि यन्ति सस्रोसतः सरस्वती तु पञ्चधा। सोदेशे भवशरिता पञ्चामृतमयानीतं पयोदधिघृतं मधु शर्करा च समायुक्त स्नानार्थं प्रतिगृह्यताम्। वयस्नानं समर्पयामि। वयस्नानान्ते दुग्धदहि सहित मधुस्नानं समर्पयामि। घृतस्नानं घृतस्नानान्ते पयसि पञ्चामृतस्नानं पञ्चामृतस्नानान्ते पुनः शुद्धोदकजलस्नानं समर्पयामि। विजयास्नानं वसिष्ठकुम्भौ भवगौद्रमार्य मुनीन्द्रदेवाचितशेखराय चन्द्रार्कवैश्वा नरलोचनाय तस्मै तस्मै वकाराय नमः शिवाय। तस्मै वकाराय नमः शिवाय। पुनः शुद्धोदकजलस्नानं समर्पयामि। शुद्धोदकजलस्नानान्ते विजयास्नानं भगवतेशां वशदः शिवाय नमः। विजयन्धनोः कपर्दिनो विशल्यो वाणवा उत अनेशन्यस्जायिकव आपुरुषनिखङ्गलिः। विजयास्नानं समर्पयामि। विजयस्नानान्ते पुनः शुद्धोदकजलस्नानं समर्पयामि। भस्मोदक गन्धोदक भस्मोदक स्नानम् एकाचमनीयं जलं समर्पयामि। यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय। तस्मै यकाराय नमः शिवाय। ॐ श्री भगवते शां सदा शिवाय नमः। भस्मोदकस्नानं समर्पयामि। ॐ त्रायुखं जमदग्नेः कश्यपस्य त्रायुखं माजदेवे कुत्रायुखं तन्नो असत्रायुखं मा। श्री भगवते शां सदा शिवाय नमः। भस्मस्नानं समर्पयामि। भस्मोदकस्नानं समर्पयामि। तदुपरान्ते पुनः एकाचमनीयं जलं समर्पयामि। एकाचमनीयं जलं समर्पयामि। गन्धोदकस्नानं पञ्चाक्षरमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमुवाप्नोति शिवेन सह मोदते। शिवेन सह मोदते। भगवते शां सदा शिवाय नमः। गन्धोदकस्नानं समर्पयामि। गन्धोदकस्नानान्ते पुनः शुद्धोदकजलस्नानं समर्पयामि। एकाचमनीयं जलं समर्पयामि। अथ महाभिषेकं भगवते श्रीशां सदा शिवाय नमः। त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धा दिगम्बराय। भस्मोदकस्नानं समर्पयामि। भगवते शां सदा शिवाय नमः। तदुपरान्ते हरिः ओं मा भूर्भुवः स्वः नमस्ते रुद्रमण्यवधूतैखवे नमः। बाहुभ्यामुदते नमः। जाते रुद्रशिवादनोरुघोरापापकासनीतयानस्तनवासन्तमया गिरसन्ताभिजागसेः ज्यामि गुङ्गिरसन्तहस्ते विवर्कसवे शिवाङ्ग्रतृताङ्कुर्माहि गुंसेः पुरुखं जगदा शिवेन वचसा त्वा गिरसाक्षावदामसि जथानः सर्वं जगते स्मगुंसुमना अशता अत्यपूच दधिभक्ता प्रथमो दैव्यो भिककांहिश्च सर्वाण्यम् सर्वासु यातु धान्यो धराचीः पराशुवा असौ यस्ताम्रो अरुण उत वग्रुः सुमङ्गलः जे चैन गुं रुद्रा अविदो दीक्षिताः सहस्रो वैखा गुं हेड ईमहे असौ जो वसर्पतनीलग्रीवो विलोहिता उतैनाङ्गोपा अदृशन्नदृशन्नुदहार्यः सदृष्टो मृडियातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुके अथो जे अशशतमानो हन्तिभ्यो कर्णमः प्रमुञ्च धन्वनस्तमुभयोराग्नेर्जां माया सते हस्तैखवः पराता भगवोपपजन्धनुः कप्रतिनो विशल्यो बाणवा उदा अनेशन्यसजायखव आवृष्णिकङ्गदेः जातर्मेषुमासेव भुवते धनोतयास्मान् विश्वतस्मय तस्तमक्ष्मया परिभुज परते धनवनो हेतिरस्मान् मृणक्विशुता अथो जैखुदिस्वारे अथमन्निधेहितं मा अवतत धनुषुगुं सहस्राक्षसते कुते निशिल्यशल्यानां मुखाशिवो नः सुमनाभो नमस्तायुधायानादताय धिक्लवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने मानो महान् पूतमानो अर्भकं मानोक्षन्तमुदमानोक्षितं मम मानो वदे। पितरं मोतमातरं मानः प्रियास्तनवो रुद्ररीरिखामानशोकेतनयमानायुक्मानो गोक्मानो असुवे कुरीरिखामानो वीरानुद्रभामिनो वधीदेहविग्मन्तः सदमितुपा हवामहे भगवतीशां सदा शिवाय नमः। पुरुषोत्तम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपादः शभूमिगुं सर्वतः ऋतुवाद्यतिष्ठदशाङ्गुलं मा पुरुषे वेदगुं सर्वं यद्भूतं च भाव्यं मा उतामृततपशेषानो यदन्नेनातिरोहति एतावानश महिमातो जायस पुरुषपादोष विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादुर्धपुरुषपादोषेह भवत्पुनः ततो विपिम्बग्रामशासनानतने ततो विराट जायत विराजो अधिपुरुषः स जातो अतियर्च तपश्चात् भूमिमतो पुरः तस्मात् सर्वभूतः साम्प्रतं प्रगदाग्जम्मा पशुस्ताचकरे पायव्यानारण्याग्राम्याश्चै तस्मात् सर्वभूतर्च सामान्यचित्रे छन्दागुंश्चिरे तस्मात् यजु तस्मात् जायत तस्मात् स्वा अजायन्त जे केचोभयातः गावो हजरे तस्मात् तस्मात् जाता अजावयः तं जजनं बर्हिति प्रोक्षन् पुरुषं जातमकृतः तेन देवा अयजन्त साध्यारिखस्य यत् पुरुषं व्यदधुः गद्धावकल्पयन्नं मुखं किमस्यासीत् कं बाहु किमूरुपादा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदसीत् वैश्यः पद्भ्याङ्गुं शूद्रौ अजायत चन्द्रमा मनसुज्जात् चक्षुः सूर्यौ अजायत श्रुत्वा द्वायुष प्राणस्य मुखात् निगृजायत नाभ्या आसीदन्तर्क्षुपुं शिष्णौर्देवौ समवर्ततापद्भ्यां भूमिदृशा स्रोतान् तथा लोकान् अकल्पयन्। हरिः ओम्। यद्वृखेण हविखा देवाय्यमतन्वतवसन्तु स्यासीद्याजङ्ग्रीग्मतिमशरदविशप्ताशासन परदस्ति सप्तसन्धाकृताः देवा यद्यज्ञन्तन्वाना अवदनपूर्वकं पशुमाजग्नेन जिग्माजन्त देवस्थानि धर्माणि प्रथमन्यासन्ना तेहनाकं महिमानः सचन्तत्पूर्वेषाध्याः सन्ति देवाः। ॐ पाञ्चजन्याय विद्महे पावमानाय धीमहि तन्नो शङ्खः प्रचोदयात्। आगमार्थं तु देवानां गमनार्थं तु रक्षतां घण्टानादं प्रकुर्वत तस्मात् घण्टां प्रपूज्यते। ओम हरि ओम। मा श्री गुरुचरण सरोज निजमन मुकुर सुधार वर्णौ रघुवर विमल जसजोधायक पलचार बुद्धहीन तन जानकी सूर्य कुमार बल बुद्ध विद्या देहि मोहि हर मुकुल सुख्यार जय हनुमान ज्ञान गुण सागर जय कपीस तिहु लोक उजागर राम दूत अतुल बलधाम आंजन पुत्र पवन सुतनामा महावीर विक्रम बजरंगी कुमति निवास सुमति के संगे कंचन बरन विरास वैसा कानन कुंडल कुंजित केसा हाथ वज्र और ध्वजा विराजे काधे मूजने उसाजे शंकर सुमन केतरी नंदन तेज प्रताप महाजगबंदन विद्यावान गुणी चातुर राम काज करबे को वातुर प्रभु चरित सुनबे को रसिया राम लखन सीता बनो सिया सूक्ष्म रूप धर दिखावा विकट रूप धर लंक जलावा भीम रूप धर असुर संहारे रामचंद्र के का सभारे लाए सजीवन लखन जियाए श्री रघुवीर हरस और लाए रघुपति की बहुत बढ़ाई तुम मम प्रिय भरत संभाई सर्वजन तुम रोजस गामे अस्के श्रीपद कंठ लगामे सनकादिक ब्रह्मादि मुनिसा नारद सारद सहित हिंसा जन कुबेर दिक्पाल जहाँ के कब को विद के कहाँ के तुम उपकार सुग्रीव में किन्हा राम मिलाए राजपद दीना तुमरो मंत्र विभीषण माना लंकेश्वर सब जग जाना जुग सहज जन पर भानु लीलियोता है मधुर फल जानो प्रमुद्र क्या में माही चले दिया आज के नाही दुर्गम का जगत की जेते सुगम अनुग्रह तुम्हारे तेते राम दुलारे तुम बारे होतना आज्ञा मित पैसारे सतुल्य है तुम्हारी सरना तुम रक्षा काहू को डरना अपन तेज सवार हुआ पाई तीनों लोग हाथ ते कापे भूत पिशाच निकट नहीं आवे महावीर जब नाम सुनावे नासे रोग हर सब पीराजपति नंत हनुमत वीरा संकट ते हनुमान छुड़ावे मन क्रम वचन ध्यान जुलावे सब पर राम तपस्वी राजा तिनके का सकल तुम साजा अव मनोरथ जो कोई विश्व अमित जीवन कृपा विचार हो जो प्रताप तुम्हारा है पर जगत 11 सात संत के तुम बारे अस निकंतर राम दुलारे अष्ट सिद्धि नवनीत के दाता अकबर दीन जानकी माता राम रसायन तुम्हारे पासा सदार और रघुपति की दासा तुम्हारे भजन राम को पावे जन्म जन्म के दुख दरावे अंत काल रघुवर पर जाय जहां धर्म हर भक्त हाई और देवता चितन धर हनुमत से सर्व सुग्रह संकट कटा मिटन सब पीरा जो सुमिरै हनुमत बलबीरा जय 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 हनुमान को साई कृपा करम गुरुदेव नाही जो सतबार पाठ कर होई छूटे बंद महासुख होई जो यह हनुमान चालीसा होई शुद्ध साखी गौरीशा तुलसीदास सदा हर चेरा कीजय नाथ हृदय हरेरा पवन तनय संकट हरण मंगल मूर्त रूप राम लखन सीता सहित हृदय वसं स्वरूप लाल देह लालित अरुधर लाल अंगुर वज्र देह दाना दल जय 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 कपशूर पवन हनुमान की जय। ओम श्री दुर्गा दिव्ये नमः महालक्ष्मी नमः। ओम नमः शंभवाय च मयो भवाय च नमः शंकराय च मस्कराय च नमः शिवाय च शिवतराय च भगवते सुरशाम्ब सदा शिवाय च। महाभिषेकं समर्पयामि महाभिषेकं समर्पयामि श्री भगवते शाम्ब सदा शिवाय नमः। महाभिषेकं समर्पयामि। महाभिषेकान्ते शुद्धोदकजलस्नानं जय शंभुनाथ दिगंबरं करुणाकरं जगदीश्वरं भयहारणं भवतारणं भयहारणं भवतारणं करुणाकरं जगदीश्वरं जय शंभुनाथ दिगंबरं करुणाकरं जगदीश्वरं भयहारणं भवतारणं भयहारणं भवतारणं करुणाकरं जगदीश्वरं करुणाकरं जगदीश्वरं जय। शम्भुनाथ दिगम्बरं करुणाकरं जगदीश्वरं करुणाकरं जगदीश्वरं करुणाकरं जगदीश्वरं। शुद्धोदकजलस्नानं समर्पयामि, महाभिषेकं समर्पयामि। श्री सत्यनारायण देवता चरणारविन्द। श्री भगवती शाम्ब सदाशिवाय नमः। नेटवर्क कनेक्शन। भगवते श्री शाम्ब सदाशिवाय नमः। वस्त्रोपस्त्रं समर्पयामि। ओम युवा शुभाशावरवीतागासौ श्रेयान् भवति जायमानः। हम धीराशा कविं मनसा देवयन्तः। वस्त्रोपस्त्रं समर्पयामि। सर्वे आवाहित प्रतिष्ठित देवी देवताभ्यो नमः। वस्त्रोपस्त्रं समर्पयामि। वस्त्राङ्गाचमनीयं जलं समर्पयामि। यज्ञोपवीतम ओम यज्ञोपवीतं परमं पवित्रं प्रजापतेर्य सहजं पुरस्तादायुष्मग्नं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्वतेजः। यज्ञोपवीतान्ते दुराचमनीयं जलं समर्पयामि। तदुपरान्ते गन्धानुलेपनम्। ॐ त्वां गन्धर्वा अखनस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखदेशो राजा विद्वान् च श्रीखण्डं चन्दनं दिव्यं गण्डाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठं चन्दनं प्रतिगृह्यताम्। गन्धानुलेपनं समर्पयामि। गन्धानुलेपनान्ते भगवते श्रीशाम्ब सदाशिवाय नमः। हनुमद्देवताः चरणारविन्दः। त्वां गन्धर्वा अखनस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखदेशो राजा विद्वानसमाध्यमुच्यतः। श्रीखण्डं चन्दनं दिव्यं गण्डाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठं चन्दनं प्रतिगृह्यतां। गन्धानुलेपनं समर्पयामि। तदुपरान्ते अक्षतां समर्पयामि। मोक्षन्नमी मदन्तयः प्रिया अधोखत अस्तोखत शुभानभो विप्राणविष्ठयामति योजान् विन्दते हरिक्षतां समर्पयामि। क्षतान्ते भस्मम्। ॐ त्रायुखञ्जमदग्नेः कश्यपस्य त्रायुखं मा देवे कुत्रायुखं तन्नो असुत्रायुखं मा भगवती शाम्ब सदाशिवाय नमः। भस्मानुलेपनं समर्पयामि। भस्मानुलेपनं समर्पयामि। भगवते श्रीशाम्ब सदा शिवाय नमः। हनुमद्देवताः चरणारविन्द भस्मोदक समर्पयामि। भस्मानुलेपनं समर्पयामि। तदुपरान्ते अक्षतान्ते पुष्पं पुष्माल्याम्। ॐ ओखदीः प्रतिमोदध्वं पुष्पवतीः प्रशुवरीः असवा इव सजितवरीर्वीरुधः पारैखडवः माल्यादीनि सुगन्धीनि माल्यत्यादीनि वै प्रभु मया हितानि पुष्पाणि पूजार्थं प्रतिगृह्यतां। महालक्ष्मी नमः। श्रीदुर्गादिभ्यै नमः। पुष्पं पुष्माल्यां समर्पयामि। भगवते श्रीशाम्ब सदाशिवाय नमः। भगवते श्रीशाम्ब सदाशिवाय नमः। पुष्पं पुष्माल्यां समर्पयामि। ॐ ओखदीः प्रतिमोदध्वं पुष्पवतीः प्रशुवरीः असवा इव सजितवरीर्वीरुधः पारैखडवः। पुष्पं पुष्माल्यां समर्पयामि। दुर्वाङ्कुरान् श्रीगणेशाय नमः। हनुमद्देवताः चरणारविन्द दुर्वाङ्कुरान् समर्पयामि। भगवते श्रीशाम्ब सदाशिवाय नमः। काण्डात् काण्डात् परोहन्ति परुखः परुखस्वरी ईवानो दूर्वे प्रदनुसहस्रेण शतेन च नमो बिल्विने च कवचिने च नमो वर्मिणे च वरूथिमे च नमः। श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च। बिल्वपत्रं समर्पयामि। बिल्वपत्रान्ते श्री सदाशिवाय नमः। सिंधूरानुलेपनम् ॐ सिन्धोरिव प्राधवनेषु फणासुब्बादप्रमियः पतयन्ति यहाः घृतसिधारा अरुखूनवाजीकाष्ठाभिन्दन्नर्मभिः विनुवमानः सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवरदनं शुभदं कामुदं चैव सिन्दूरं प्रतिगृह्यताम्। सिन्दूरानुलेपनं समर्पयामि श्रीभगवते शाम्ब सदाशिवाय नमः। श्रीभगवते शाम्ब सदाशिवाय नमः। पार्वती दिव्याः चरणारविन्द सिन्दूरानुलेपनं समर्पयामि नानापरिमलद्रव्याणि। ॐ अहिरिव भोगः व्रजेति बाहुञ्जाया हेतिं परिबाधमाना हस्तग्नो विशुभावयुनानि विद्वान् पुमा पुमा गुंसां परिपातु विश्वदा। भगवते शाम्ब सदाशिवाय नमः। नानापरिमलद्रव्याणि समर्पयामि। नानापरिमलद्रव्यान्ते अवीरं च गुलालं च चोवा चन्दनमेव च अवीरेणार्चितो देव मतः शान्तिं प्रयच्छ मे। नानापरिमलद्रव्याणि समर्पयामि। श्रीहनुमद्देवताः चरणारविन्द नानापरिमलद्रव्याणि समर्पयामि। अवीरं च गुलालं च चोवा चन्दनमेव च अवीरेणार्चितो देवः मतः शान्तिं प्रयच्छ मे। नानापरिमलद्रव्याणि समर्पयामि। नानापरिमलद्रव्यान्ते सुगन्धितित्रं समर्पयामि। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात्। सुगन्धितित्रं समर्पयामि। सुगन्धितित्रान्ते धूपम् आघ्रापयामि। ॐ धूरश ध्रुवध्रुवन्तं ध्रुपतं ज्योत्स्नां ध्रुपतितं ध्रुपयं वयं ध्रुवामह देवानामभिमन्यतमगुंसन्तमं पप्रतमञ्जुष्टतमं देवहूतमं धूपम् आघ्रापयामि। प्रत्यक्षदीपमं चन्द्रमा मनसुज्जात्युच्छोः सूर्यौ अजायत श्रोत्वात् वायुष्प्राणसमुखात् ग्रजायत दीपस्य देवताभ्यं दीपं दर्शयामि। दीपान्ते आचमनीयं जलं समर्पयामि। हस्तो प्रक्षाल्य अमृततुल्यनैवेद्यम्। ॐ नाभ्या आसीदन्तर्क्षगुं शिष्णौर्द्यौः समोर्धतापद्भ्यां भूमिदृशः स्रोतान् तथा लोकान् अकल्पयन्न नैवेद्यं निवेदयामि। नैवेद्यान्ते आचमनीयं जलं समर्पयामि। ऋतुफलानि समर्पयामि। ॐ त्रायुखं जमदग्नेः कश्यपस्य त्रायुखं मा देवे त्रायुखं तन्नो असुत्रायुखं मा भगवते शाम्ब सदाशिवाय नमः। नानापरिमलद्रव्याणि समर्पयामि। नैवेद्यं निवेदयामि। नैवेद्यान्ते आचमनीयं ऋतुफलान् समर्पयामि। सफलताम्बूलानि। ॐ शतपुरुषेण विखादेवाय्यमदन्वतवसन्तु स्यासीत्याज्यं ग्रीक्म इदमः शरद्धभिः तत्परान्ते द्रव्यदक्षिणान्। ॐ जदत्तं जदपरादानं जदपूर्तञ्जाश्च दक्षिणाः तदग्निर्विश्वकर्मणः स्वर्देवे खुनो दधत हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् तदाधार पृथिवीं द्यामुते मां कस्मै देवा यः विखाविधेम्मा। द्रव्यदक्षिणान् समर्पयामि। द्रव्यदक्षिणान्ते प्रदक्षिणान् समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिणायां पदे पदे प्रदक्षिणायां पदे पदे। अथ प्रार्थनाम्। ॐ विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगद्धिताय नागाननाय श्रुतियज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। या श्री स्वयं प्रकृतीनां भवनेष्वलक्ष्मीं पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धां सतां कुलजना प्रभवस्य लज्जां तां त्वां नतास्म परिपालय देवि विश्वम्। ॐ नमो नमस्ते स्फटिकप्रभाय सुश्वेतहाराय सुमङ्गलाय ध्रुवासहस्ता यजसासनाय जलाधिनाथाय नमो नमस्ते जलाधिनाथाय नमो नमस्ते। ब्रह्मा मुरारिस्त्रिपुरान्तिकारी भानुशशेकोमिशितो बुधश्च गुरुश्च शुक्रशनिराहुकेतव सर्वे ग्रहाः शान्तिकरा भवन्तु। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपत्ते। अरुणकमलसंस्था तद्रजः पुञ्जवर्णा करकमलधृतेष्टा भीतियुग्माम्बुजा च मणिमुकुटविचित्रा लङ्किता कल्पजालै सकलभुवनमाता सन्ततं श्रियै नमः। श्रीदुर्गादेव्यै नमः। ॐ प्रार्थनान् नमस्कारान् समर्पयामि। लोकाभिरामरडरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये। आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे। ॐ संख्याता सहस्रार्जे रुद्रादिभूम्यां मादेखाकुं सहस्रयो जनेव धनवानि तन्वसे जनेव धनवानि तन्वसे। भगवते शाम्ब सदाशिवाय नमः। आत्मा त्वं गिरिजा मतेः सहचरा प्राणः शरीरं गृहं पूजाते विषयोगभोग रचनां निद्रा समाधि स्थिते संचारः पदयो प्रदक्षिण विधि स्तोत्राणि सर्वा गिरो यद्दत्कर्म करोमि तत्त्वदखिलं स्तम्भो स्तवाराधनं। भगवते श्रीशाम्ब सदाशिवाय नमः। प्रार्थनां नमस्कारान् समर्पयामि। अनेन यथाशक्तिकृतेन कृतार्चनेन पूजनेन पूजितदेवी देवताः चरणारविन्दप्रियन्तान् नमः। यदक्षरपदभ्रष्टं मात्राहीनं चेत् भवत् तत्सर्वं क्षम्यतां देव। प्रसीद परमेश्वर प्रसीद परमेश्वर। भगवते साम्ब सदाशिवाय नमः। गणेशाम्बिकाभ्यां नमः। श्रीशाम्ब सदाशिवाय नमः। श्री भगवते शाम्ब सदाशिवाय नमः।